व्याख्यान रूपा काचन योजना सरल संस्कृत भाषया सांख्यदर्शने योगदर्शने च पदानि स्वीकृत्य तस्य व्याख्यानं योगसूत्र सांख्यसूत्रगत पदानां विषयाणां च सरलया शैल्या निरूपणमिति एका योजना स्वीकृता आसीत्। तत्र अयं जनः मार्गदर्शी महर्षिः आसीत्। अस्य मार्गदर्शनं सर्वदा अस्माभिः स्वीकृतं, तदर्थं वयम् अधमरणाः स्मः। अद्य अयं प्रथमं व्याख्यानं करिष्यति। हेय हेहितु हान हानोपादेय स्वरूपम् इति विषयमधिकृत्य स्वीयं व्याख्यानं विधास्यति। पूर्णप्रज्ञ संशोधन मन्दिरद्वारा केन्द्रीय संस्कृत विश्वविद्यालयद्वारा अस्मै सादरं स्वागतम्। अत्र अन्तर्जालमाध्यमेन प्रचाल्यमानायाम् अस्यां संगोष्ठ्यां पूर्णप्रज्ञ विद्यापीठीयाः विद्वांसः, संशोधन मन्दिरस्थाः विद्वांसः, अन्ये च अन्तर्जालमध्ये अनेके विद्यार्थिनः विद्यार्थिन्यः सर्वे अत्र व्यापृताः भवन्ति, श्रोतारः भवन्ति। सर्वेभ्यः सादरं स्वागतं व्याहरामि। इदानीं स्वीय विषयमधिकृत्य जयरामन् महोदयः व्याख्यानं प्रददातु इति अहम् आदरेण सम्प्रार्थये। न्योस्मि आचार्याः, अनुगृहीतोस्मि। अत्र अस्मिन् कार्यक्रमे पूर्ण संशोधनमन्दिरेण विश्वयोगसन्दर्भे सञ्चाल्यमाने अस्मिन् कार्यक्रमे विशिष्य पातञ्जलयोगसूत्राणां विषये या व्याख्यानमाला समायोजिता, आमन्त्रितः अहं नितान्तम् आत्मानं धन्यं अनुगृहीतं मन्ये। साक्षात् अहं विषयं प्रविशामि। तत्र अस्माकं आरम्भे आरम्भं करोमि। योगचित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहुपुरुषाकारं शङ्खचक्रासिधारिणं सहस्रशिरसं श्वेतं प्रणमामि पतञ्जलिं। श्रीमते अनन्ताय नागराजाय नमो नमः। सर्वेषां प्रणामाः, सर्वेभ्यः नमस्काराः। तत्र अद्यतन विषयः, मह्यं प्रदत्तः विषयः चतुर्व्यवस्था योगसूत्रस्था। तत्र आदौ अहं अधुना सर्वत्र इति समाचर्यते, सर्वत्र तत्सन्दर्भे योग विषये का धारणा अस्ति, सामान्यतः लोके का लोकप्रतीतिः का अस्ति योगस्य विषये इति वयं यदा चिन्तयामः, तत्र अत्यन्तं प्रमुखतया वयं यदा पश्यामः, तत्र आसन प्राणायामादयः अभ्यासाः ये सन्ति ते अत्यन्तं प्रसिद्धाः सन्ति। तत्र योगद्वारा रोगनिरोधकशक्तिः वर्धते, स्वास्थ्यसंरक्षणं भवति, फिट्नेस् इत्यादि उच्यते। सा एका धारणा अस्ति। फिट्नेस् मेंटेनिंग द हेल्थ इति उच्यते, तद् सा एका धारणा अस्ति। तदर्थं योगाभ्यास योगरताः बहवः दृश्यन्ते प्रपञ्चे। अग्रे किञ्चिदग्रे वयं गच्छामः चेत् तत्र योगः काचित् चिकित्सा पद्धतिः इत्यपि तत्र इदानीं विशिष्टं स्थानं प्राप। तदपि विशिष्य तत्र वैज्ञानिक गवेषण पुरस्सरं तत्सर्वं निरूप्यमानं च वर्तते। तत्र अष्टांग योगद्वारा हठयोग साधनानि यानि च सन्ति, तद्वारा च मनुष्याणाम् आधिव्याधि उपायः अपि योगः इति।
हेल्थ एंड फिटनेस इति एका दृष्टिः एका धारणा योगस्य दृष्ट्या अनन्तरम् आधिव्याधि शमनाय निर्वहणाय योगः सहकरोति थेरपी इति एका चिकित्सा पद्धतिः इति अपि एका धारणा अस्ति एतद् अत्यन्तं प्रमुखं यतोहि शरीरम् आद्यं खलु धर्मसाधनम् इत्युक्तप्रकारेण सत्यम् आधिव्याधि निवारणम् अपेक्षितं शरीरं च स्वस्थं भवेत् तदग्रे च जीवने तावता आरोग्येनैव जीवनं तत्र सिद्धं वा वयं निरोगाः चेत् तावता एव जीवने यत् प्राप्तव्यं तत् प्राप्तं वा इति चेत् नैव भवति यतो जीवनस्य किम् उद्देश्यं किं लक्ष्यं किं प्राप्तव्यमस्ति के पुरुषार्थाः सन्ति अत्यन्तं परमपुरुषार्थः कः तदेव खलु शाश्वतं स्थानं प्राप्तव्यमस्ति इदानीं अनुभवाः एते सर्वेपि भवन्ति पुनः तत्र आगमापायिनो अनित्याः इति गीतोक्तप्रकारेण एतेषां निरन्तरं परिवर्तनं भवत्येव अधुना शिरोवेदना गता चेत् अग्रे अन्या काचित् वेदना भवति इत्येवं सर्वम् आगमापायितया सर्वं भवति यत् शाश्वतं पदं प्राप्तव्यमस्ति तस्य कः उपायः तत्र किं प्राप्तव्यम् अस्माभिः कथं प्राप्तव्यम् इत्यादि चिन्तनं तत् धीरतया यदा वयं चिन्तयामः तद् विश्वतोमुखं चिन्तनं सर्वस्पर्शि चिन्तनं जीवनपथप्रदर्शकं चिन्तनं तत् अपि योगदर्शनं वर्तते अतः स्वास्थ्य रक्षणम् आधिव्याधि निर्वहणं प्रदर्शकं पुरुषार्थं प्रति पुरुषार्थ प्रापकं परमपुरुषार्थ प्रापकमपि दर्शनं वर्तते योगः इति एवं नाना धारणाः सन्ति अत्र यः च परमपुरुषार्थः अथवा मोक्षरूपः दुःखनिवृत्तिरूपः सर्वथा दुःखनिवृत्तिरूपः यः अस्ति तत्प्राप्त्यर्थं तद्दृष्ट्या तत्सन्दर्भे एव अस्माभिः अत्र चतुर्व्यूहव्यवस्था इति अद्यतनं शीर्षकं तस्य चिन्तनम् अत्यन्तं वैशिष्ट्यम् आवहति चतुर्व्यूहव्यवस्थया योगः कथम् अस्मान् तत्र नयति परमपुरुषार्थं प्रति इति तत्र इदं सूचयति एषा चतुर्व्यूहव्यवस्था तच्चिन्तनं तन्मार्गे अस्मान् प्रेरयति इति तत्र चतुर्व्यूह संदर्भे तत्र चतुर्शब्दः अस्ति अनन्तरं व्यूहः इत्यस्ति व्यूह नाम विन्यासः नाम चतुर्भिरङ्गैः विन्यासः क्रियते व्यवस्था क्रियते यया व्यवस्थया वयं प्रेरिताः तत्र यया व्यवस्थया यस्याः व्यवस्थायाः मार्गदर्शनेन वयम् अस्माकम् आत्यन्तिकीं दुःखनिवृत्तिं प्राप्नुमः सा चतुर्व्यूहव्यवस्था तदर्थम् अस्माभिः चिन्तनं करणीयमस्ति एतदेकम् अन्यतपि लौकिकदृष्ट्यापि लौकिकजीवननिर्वहणार्थमपि नानाविधसमस्याः समायान्ति समस्यानां सम्मुखीकरणं कथम् इति चेत् तत्र चतुर्भिः सोपानैः अस्माभिः समस्यायाः विश्लेषणं कर्तुं शक्यते समस्यायाः परिहारः अपि प्राप्तुं शक्यते एतदपि चतुर्व्यूहव्यवस्थया सूच्यते इत्येवं प्रकारद्वयेन लौकिकदृष्ट्या पारमार्थिकदृष्ट्या उभयथापि चतुर्व्यूहव्यवस्थायाः तत्र महत्त्वं वर्तते तद्विषये अयम् उपोद्घातः तद्दृष्ट्या वयं किञ्चित् अग्रे चिन्तयामः अन्यदपि योगशास्त्रमपि किञ्चित् समग्रतया ज्ञातव्यं समासेन परिचयः प्राप्तव्यः समग्रतया ज्ञातव्यं किञ्च समासेन तस्य परिचयः प्राप्तव्यः इत्येतदर्थमपि चतुर्णां व्यूहानां हेयं हेयहेतुः हानं हानोपायः इति चतुर्णां परिचयः अत्यन्तम् अपेक्षितः भवति यतोहि अनन्तशास्त्रं बहु वेदितव्यम् अल्पश्च बहवश्च विघ्नाः यत् सारभूतं तदुपासितव्यम् अद्य योगदिनं योगदिने योगस्य सारः कः योगदर्शनस्य सारः कः पतञ्जलि महर्षिणा प्रदत्तस्य योगशास्त्रस्य किं तात्पर्यं कुत्र नैर्भर्यं किं हृदयं तस्य शास्त्रस्य इति यदि वयं जिज्ञासवः तदर्थमपि योगसारः योगस्य हृदयं ज्ञातुमपि चतुर्व्यूहव्यवस्थायाः परिचयः अस्माभिः प्राप्तव्यः इति नाना प्रयोजनानि सन्ति इति चतुर्व्यूहव्यवस्थायाः एषा
पृष्ठभूमिः यथा मया उक्तं योगशास्त्रे चत्वारः व्यूहाः नाम चत्वारः विन्यासाः चत्वारि अङ्गानि सन्ति समग्रतया समग्रं तत्त्वं परिचाययन्ति तानि चत्वारि अङ्गानि हेयं नाम यत् धातुं योग्यं तद् व्यूहावयवेषु एकः भागः तत्र हेयम् इति हातुं योग्यं त्यक्तुं योग्यं निवारयितुं योग्यं किं योगशास्त्रदृष्ट्या दुःखं जीवने दुःखानि वयम् अनुभवामः दुःखमेव हेयं दुःखं निवारणीयं निवारयितुं योग्यं किम् इति चेत् दुःखम् अनन्तरं तत्र व्यूहे द्वितीयम् अङ्गं किं भवति इति चेत् हेय हेतुः दुःखं निवारणीयं तर्हि कथं निवारयितुं शक्यते दुःखस्य किं कारणं तत् अन्विष्यते चेत् दुःखं वास्तविकरूपेण निवारयितुं शक्यते स हेय हेतुः इति तृतीयं हानम् इति दुःखं विनिवार्य या स्थितिः परमानन्दस्य स्थितिः प्राप्तव्या यादृशी अवस्थितिः यद् अवस्थानं चैतन्यरूपेण अवस्थानं यत् प्राप्तव्यं तत् विमोचन पुरस्सरं यतो अस्माभिः भाव्यं मोक्षः कैवल्यम् इत्यादि पदप्रयोगः अपि भवति अनन्तरं तत् स्थितिप्राप्त्यर्थं कैवल्यप्राप्त्यर्थं के उपायाः एवं व्यवस्थितरूपेण एतानि चत्वारि अङ्गानि भवन्ति एतेषां विषये एव समग्रमपि योगदर्शनं सर्वाण्यपि योगसूत्राणि अत्र समग्रतया संकलयितुं शक्यानि इति चतुर्व्यूहानां विषये एषः अल्पः परिचयः इतोपि किञ्चित् विस्तरेण एतद्विषये चर्चां कुर्मः ततः पूर्वम् इयं चतुर्व्यूहव्यवस्था केवलं योगशास्त्रे एव प्रसिद्धा इति न योगशास्त्रे अत्यन्तं चतुर्व्यूहव्यवस्थायाः महत्त्वम् अस्ति एवम् इतरेषु शास्त्रेषु अपि अस्याः व्यवस्थायाः प्रसिद्धिः वर्तते यथा आयुर्वेदे अपि चतुर्व्यूहव्यवस्थायाः प्रामुख्यं दीयते चरकसंहितायाम् एवमस्ति भिषग्द्रव्याण्युपस्थाता रोगी पादचतुष्टयं गुणवत्कारणं ज्ञेयं विकारद्युपशान्तये इति श्लोकः अस्ति चरकमहर्षिः प्रणिनाय तत्र भिषक् नाम वैद्यः द्रव्याणि यैः पदार्थैः तत्र भेषजं निर्माति औषधं निर्माति तानि द्रव्याणि अनन्तरम् उपस्थाता नाम परिचारकः रोगी कश्चित् भवति तस्य परिचर्या करणीया उपस्थाता तृतीयः समीपे तिष्ठति तदा समीपे भूत्वा रोगिणः उपचारादिकं करोति सः उपस्थाता अनन्तरं चतुर्थः रोगी यः रोगग्रस्तः अस्ति एवं नाम सः अपि सहकुर्यात् चिकित्सा पद्धतौ चिकित्सा प्रक्रियायां सोऽपि सहकुर्यात् भिषक् द्रव्याणि उपस्थाता रोगी इति चत्वारः पादाः एतेषां गुणवत्तानुसारं तत्र चिकित्सायाः प्रभावः भवति इति तत्रापि चत्वारः पादाः चिकित्साशास्त्रे प्रसिद्धाः इति वयं द्रष्टुं शक्नुमः बौद्धधर्मे अपि एतेषां आर्यसत्यानि इति अपि अस्य प्रसिद्धिः वर्तते धर्मचक्रप्रवर्तनसूत्रम् इत्यस्ति तत्र इदं दुःखम् अयं दुःखसमुदयः अयं दुःखनिरोधः इयं दुःखनिरोधगामिनी प्रतिपत् इत्येवं तत्रापि दुःखं दुःखसमुदयः दुःखनिरोधः दुःखनिरोधगामिनी प्रतिपत् इति तत्र महात्मना बुद्धेनापि तत्र चतुर्व्यूहव्यवस्था प्रदर्शिता किञ्च वैष्णवशास्त्रेष्वपि वयं अन्यामेव काञ्चित् चतुर्व्यूहव्यवस्थां पश्यामः भगवतः नारायणस्य चत्वारः व्यूहाः इति अत्र सङ्कर्षणः प्रद्युम्नः वासुदेवः अनिरुद्धः सा व्यवस्था भिन्ना एव परन्तु एवं चतुर्व्यूहव्यवस्था इत्येतत् कुत्रचित् कोशेषु दृश्यते तत्र सामदानभेद दण्डाः इति ये उच्यन्ते अर्थशास्त्रे तेऽपि तत्र कुत्रचित् व्यूहपदेन व्यपदिश्यन्ते इत्येवं चतुर्धा चिन्तनं चतुर्णां सोपानानां रचनम् इत्येतत् बहुषु शास्त्रेषु प्रसिद्धं विशिष्य हेय हेतु हानहानोपाय इत्येषः विषयः आयुर्वेदे बौद्धशास्त्रे योगशास्त्रे च विशिष्य अस्य प्रसिद्धिः वर्तते
पुनः व्यासाचार्याणां योगशास्त्रस्य चतुर्व्यूह व्यवस्था या अस्ति तस्य प्रेरणा कुतः इति वयं यदा चिन्तयामः स्वयं व्यासभाष्ये नाम योगसूत्राणां प्राथमिकं भाष्यम् अत्यन्तं प्राचीनतमं भाष्यं व्यासभाष्यम् इति तत्र सम्प्रदायो वर्तते तत्र तस्मिन् व्यासभाष्ये एव तत्र चतुर्व्यूह व्यवस्थायाः प्रेरणा स्रोतः किम् इति एतद्विषये कथितमस्ति व्यासभाष्यवचनमिदमस्ति यत् यथा चिकित्साशास्त्रं चतुर्व्यूहं रोगः रोगहेतुः आरोग्यं भैषज्यमिति एवम् इदं शास्त्रं चतुर्व्यूहमेव तद्यथा संसारः संसारहेतुर्मोक्षः मोक्षोपायः इति तृतीयपादस्य पंचदशे सूत्रे व्याख्यानावसरे तस्य व्याख्यानावसरे एवं व्यासाचार्याः कथयन्ति रोगः रोगहेतुः आरोग्यं भैषज्यम् इति चिकित्साशास्त्रस्य नाम यत् चरकसंहितायां दृष्टं ततः भिन्नमेव यत्किञ्चित् तत्र पादचतुष्टयम् अस्माभिः अत्र अवलोक्यते नाम अयमपि विचारभेदः दृश्यते किञ्च अत्र संसारः संसारहेतुः मोक्षः मोक्षोपायः इति एवं चतुर्व्यूहः अस्मिन् शास्त्रे तर्हि योगशास्त्रस्य चतुर्व्यूह व्यवस्थायाः प्रेरणा चिकित्साशास्त्रात् इति स्वयं व्यासवचनात् अस्माभिः अवबोद्धुं शक्यते इति एषः परिचयः चतुर्व्यूह व्यवस्थायाः मूलतः चिकित्साशास्त्रं प्रेरकम् इति भाति ततः योगशास्त्रेपि अस्य स्वीकरणं जातम् एवं व्यवस्था तत्र उपयुक्ता अस्ति सूत्रेषु इति वयम् अवगन्तुं शक्नुमः। इदानीम् एकैकशः तत्र यावान् समयः तदनुगुणम् एकैकशः हेयं हेयहेतुः हानं हानोपायः इति चतुर्णां विषये किञ्चित् चिन्तयामः। आदौ हेयम् इति तत्र हातुं योग्यं निवारयितुं योग्यम् इति तत् हेयं भवति। तर्हि तत्र योगसूत्रम् एकं प्रसिद्धं सूत्रं वर्तते हेयं दुःखम् अनागतम् इति षोडशं सूत्रमिदं द्वितीयपादस्य योगसूत्राणां द्वितीयपादस्य षोडशं सूत्रं किं हातुं योग्यं किं निवारणीयम् अस्माकं जीवने सांसारिके जीवने वयं यदा सजीवाः भवामः तर्हि निवारणीयेषु अत्यन्तं प्रमुखं किम् इति चेत् दुःखम्। यतोहि अत्यन्तं स्वाभाविकः मानव व्यवहारः भवति सुखं मे भूयात् दुःखं मा भूत् इति मानवस्य केवलं न प्राणिमात्रस्य इयं वाञ्छा भवति यत् अहं सर्वदा सुखी स्यां मम दुःखं न भवेत् इति दुःखमेव हेयम् इति सूत्रं कथयति। किञ्च तत्र एकं विशेषणमपि अस्ति तत्र अनागतं दुःखं हेयम् इति तदेव वैशिष्ट्यम् आवहति। नाम अतीतं दुःखं निवारयितुं शक्यते वा न वर्तमाना काचित् पीडा अस्ति सा च तस्यापि भाष्ये अतीतस्य गतत्वात् वर्तमानस्य उपभोगेनैव तदेव दुःखं हेयं भवति इति व्यासाचार्याणाम् इदमपि वचनमस्ति। अत्यन्तं प्राक्टिकल् इति यद् उच्यते अत्यन्तं तत्र प्राग्माटिक् एंड प्राक्टिकल इति पदं प्रायोगिकं चिन्तनम् अस्ति। अतः प्राक्तनस्य विषये परितापेन विद्यमानस्य विषये व्यथिततया किमपि कर्तुं न शक्यते। विद्यमानस्य निर्वहणं करणीयम् आगामिनः दुःखस्य निवारणं कर्तुं शक्यते। पूर्णतया कस्य निवारणं कर्तुं शक्यते इति चेत् आगामिनः अनागत दुःखस्य विद्यमानस्य दुःखस्य निवारणं कर्तुं न शक्यते। यतोहि विद्यते शरीरे मनसि वा एकेपि क्लेशाः सन्ति तेषां तत्र हेयत्वं न भवति उपभोग्यत्वम् एव भवति। तत्र तस्य उपभोगेनैव क्षयः इति भाष्यवचनमपि अस्ति। अतः पूर्णतया निवारणीयं चेत् अनागतस्य दुःखस्य विषये एव इति। अतः भारतीय दर्शनस्य विषये तत्त्वशास्त्रस्य विषये वदति अदर्वर्ल्ड्ली नाम सर्वं परित्यज्य अन्यत्र कुत्रापि वने वा तत्र अरण्ये वा कुत्रापि आत्मानं समाच्छाद्य तत्र उपवेष्टुं मार्गं निर्दिशन्ति इति पाश्चात्यानां विशेषेण तत्र खण्डनं भवति। वस्तुतः न इदं वचनमेव तत् प्रमाणं यत् जीवनं सम्मुखीकरणीयं
कथं सम्मुखीकरणीयम् इति चेत् अनागत दुःख निवारणार्थं या सिद्धता तत्पुरस्सरं जीवनं सम्मुखीकरणीयं। जीवनात् धावनं पलायनं न कदापि अस्माकं धर्मे वर्तते। अतः सम्मुखीकरणीयम् इत्यस्य अनागतं दुःखं हेयम् इति वचनेन एव अस्माकम् एकं प्रमाणं लभ्यते इति। एवं चेत् तर्हि तत्र दुःखम् इति उच्यते, अनागतं दुःखम् इत्यपि उच्यते। तर्हि कीदृशं दुःखम् इति चेत् योगशास्त्रस्य प्रेरकं शास्त्रं भवति सांख्यशास्त्रं। तत्र आरम्भे एव उच्यते दुःखत्रयाभिघाता। दुःखत्रयस्य अभिघातः भवति। आध्यात्मिकं दुःखम्, आधिभौतिकं दुःखम्, आधिदैविकं दुःखम् इत्येवं त्रिषु स्तरेषु दुःखं मनुष्यैः अनुभूयते। तदेव दुःखस्य निर्वचनं विस्तारः तत्र अस्माभिः ज्वरशिरोरोगादयः, व्याघ्रचोरादयः, अन्यत् इति ज्वरशिरोरोगादयः तावत् आध्यात्मिकं दुःखम् इत्युच्यते। अनन्तरं व्याघ्र चोरादयः आदिभौतिकं दुःखम्, आदिदैविकं दुःखम् इत्येतत् प्रकृतेः वशात् यद्यत् प्राप्यते अथवा अन्यविध शक्तयः दृष्ट्यगोचराः शक्तयः ततः प्राप्यमाण पीडाः याः भवन्ति ततः निवारणम् इत्येवं तादृशी त्रिभिः विधैः दुःखैः मनुष्यः तत्र व्यथितो भवति। तस्मात् निवारणं तद्दुःखं नितान्तम् अनुभूयते सर्वैः। ततः तादृशं दुःखं निवारणीयमिति। अन्यत् जीवने सुखमपि भवति वा इति प्रश्नः यदि भवति, किञ्चित् तात्विकचिन्तनं कृतमस्ति तत्र योगसूत्रकारैः, पतञ्जलिमहर्षिभिः। किमुच्यते इति चेत् परिणाम ताप संस्कार दुःखैः गुणवृत्ति विरोधाच्च दुःखमेव सर्वं विवेकिनः इति तत् सूत्रं। दुःखविषये बहु चिन्तनं कृतमस्ति। दुःखं हेयं तच्च दुःखम् आध्यात्मिक आधिदैविक आधिभौतिक भेदेन त्रिधा। तर्हि दुःखम् इति चेत् सुखमपि भवति वा अस्मिन् सांसारिके जीवने इति चेत् विवेकिनां तु दुःखमेव इदम्। अविवेकिनः ते कदाचित् अस्मिन् सांसारिके जीवने सुखं पश्येयुः। विवेकिनां तावत् सर्वमेव दुःखं यत् सुखमिति अनुभूय विवेकिनां तावत् तदपि दुःखमेव, तत्रापि दुःखबीजम् अस्त्येव। यावत्पर्यन्तं प्रकृतिसम्बद्धतया जीवनं नाम सत्वरजस् तमोगुणात्मिका या प्रकृतिः तत्संयुक्ततया जीवनं यावत्पर्यन्तं व्याप्रियते अस्माभिः मानवैः, तावत्पर्यन्तं सर्वोऽपि अनुभवः तत्र दुःखबीजान्वितः एव। सुखवद् भासमानमपि दुःखमेव इति सूत्रकारः कथयति। परिणामताप संस्कार दुःखैः गुणवृत्ति विरोधाच्च दुःखमेव सर्वं विवेकिनः। विवेकिनः सर्वोऽपि अनुभवः सर्वात्मना दुःखमेव भवति इति। तत्र एकं व्यासभाष्य वचनं विवेकिनां कीदृशी दृष्टिः भवति, अविवेकिनां कीदृशी दृष्टिः अस्य संसारस्य विषये, जीवन व्यवहार विषये इत्यत्र एकम् अत्यन्तम् अद्भुतम् उदाहरणं तत्र भाष्यकारैः दीयते व्यासाचार्यैः। तैः उच्यते अक्षिपात्रकल्पो हि विद्वान् इति। तत्र विदुषां विद्वांसः एव विवेकिनः एव तर्हि सर्वं दुःखम् इति कथं पश्यन्ति इति चेत् ते अक्षिपात्रकल्पाः इति विद्वांसः। तन्नाम किम्? अक्षिपात्रं नेत्रम् अस्ति, तत्र किमस्ति इति चेत् एकः अत्यन्तम् अनिष्टः धूलिकणः पतति चेदपि नितान्तं वेदना भवति। रक्तवर्णः भवति, जलस्रावः भवति, अश्रुपातः नितान्तं भवति। यावत्पर्यन्तं सः सुसूक्ष्मः कणः बहिर्नायाति तावत्पर्यन्तं पीडा, तावत्पर्यन्तं व्यथा। तादृशः इति स्वानुभवं तत्र इन्द्रियैः समर्प्यमाणाः ये विषयाः, अनन्तरं जीवने च व्यवहाराः ये सन्ति, तान् सर्वानपि एवं सूक्ष्मेक्षिकतया तत्र अक्षिपात्रे यादृशी संवेदनशीलता भवति, तावत् मनसि विवेकिनः मनसि तावती प्रज्ञा तावद् अवधानं भवति इति। परन्तु विवेकिनां सामान्यजनानाम् अस्माकं कथम् इति चेत् यथा सामान्य हस्त
उपरि कश्चित् धूलिकणः महदेव किञ्चित् वस्तु पतति चेदपि कदाचित् वयं तत् तिरस्कृत्य अग्रे गच्छामः। यतोहि सर्वं तत्र अत्यन्तं सम्यक् न विवेच्यते अविवेकिभिः इति, परन्तु विवेकिनः एकैकमपि जीवनानुभवं तत्र अत्यन्तं सूक्ष्मतया तेषां तत्र परामर्शः भवति इति कारणेन एकैकस्मिन्नपि अनुभवे ते दुःखबीजमेव पश्यन्ति। नाम प्रकृतिसम्बद्धे एकैकस्मिन्नपि अनुभवे ते दुःखमेव पश्यन्ति। अतः सुखस्य आशा प्रकृतिसम्बन्धेन न करणीया, सुखस्य आशा सर्वदापि स्वरूपावस्थानेनैव प्राप्तव्या। तन्नाम सच्चिदानंद स्वरूपे आत्मनि अवस्थानेनैव तत्र यत् निरतिशयं सुखं प्राप्यते ततः एव सुखस्य प्रतीक्षा आशा करणीया। प्रकृति संबद्धे जीवने सत्वरजस्तमोमये जीवने सुखस्य आशा न करणीया इति आशयः। अतः एवं दुःखस्य विवेचनं तथा तत्र परिणाम दुःखं भवति इति। परिणाम कश्चित् मधुमेह रोगग्रस्त तत्र दुःखस्यापि इतोपि दीर्घः विमर्शः हेयस्य विषये। नाम यस्य निवारणं करणीयं हेयस्य तस्य विषये स्पष्टबोधेन विना, नाम यत् लक्ष्यं प्राप्तव्यं तस्य लक्ष्यस्य अवगमनेन विना तत्र कश्चित् यात्रार्थं प्रवृत्तः चेत् कथं दिग्भ्रान्तः भवति। अतः अत्यन्तं हेयम् इत्यस्य विषये एव नितान्तं तत्र विमर्शः, अत्यन्तं सूक्ष्माः विषयाः तत्र उक्ताः। तत्र परिणाम दुःखं, ताप दुःखं, संस्कार दुःखं, अनन्तरवृत्ति विरोधः इति अस्माकं सुखरूपेण ये अनुभवाः भवन्ति तेषामपि तत्र दुःखान्तता एव इति एतैः तत्र प्रदर्श्यते योगसूत्रकारैः। नाम कश्चित् डायबिटिक् अस्ति, मधुमेह रोगग्रस्तः अस्ति, अधुना सः सुखम् अनुभवति, किञ्चित् मधुरं खाद्यं खादति, तत् परिणामः भवति, दुष्परिणामः भवति। अतः अधुनातनः सुखानुभवः परिणामतः दुःखं ददाति इति कारणेन अधुनातनः मधुमेहिनः मधुमेह रोगग्रस्तस्य यः अधुनातनः सुखानुभवः सोऽपि दुःखरूपः एव। अतः इदं परिणाम दुःखं सर्वत्र भवति, केवलं रोगग्रस्तस्य इति न, बहूनामपि। आपाततः यत्किञ्चित् सुखमिति मत्वा गच्छामः, मृगतृष्णायते, अन्ते तस्य परिणामः अत्यन्तं दुष्परिणामः भवति इति परिणाम दुःखं। तापदुःखं भवति, नाम तापदुःखं नाम यदा अनुभूयते तदानीमेव पूर्वतनम् उदाहरणं तावत् विकारसमये अस्य अनुभव विषयस्य सेवनसमये कश्चित् सन्तोषावभासः भवति, परन्तु परिणामतः दुःखं भवति। परन्तु तापदुःखम् इति तादृशं भवति यत् अधुनैव तापयति। केचन तत्र खाद्य भोजनापणान् प्रति गच्छन्ति यत्र अत्यन्तं कटु, अत्यन्तं पञ्जन्ति इति उच्यते, तादृशम् आहारमेव सेवन्ते। तत्र खादनसमये एव समग्रं दहति अस्माकं तत्र कट्वं लवणात्युष्ण तीक्ष्ण रूक्ष विदाहिनः तदेव प्रियं केषाञ्चन भोजनं तत्र राजसिकानाम्। अतः तादृशः अनुभवसन्दर्भे एव व्यथाजनकः, तादृशं तत् सुखमिति भावयन्तः तत् सेवन्ते जनाः। अतः बहु अत्युष्णं काफी पानं बहूनां प्रियं भवति, अनुभवः पीडाजनकः, तथापि तदेव इष्यते। अत्यन्तं कटु खाद्यते बुद्धिपुरस्सरं, पर अनुभवः तापात्मकः, तथापि जनाः तत्र प्रवृत्ताः भवन्ति। एवं तत्र तापदुःखमिति परिणामतः दुःखं, तापतः अधुनैव लैव् प्रेजेंट कंटिन्यूअस इति यदुच्यते तदानीमेव दुःखानुभवः। संस्कार दुःखं कश्चित् अत्यन्तं समीचीनः सुखानुभवः प्राप्तः। उदाहरणार्थं संगीतसभां काञ्चित् अहं गच्छामि, सम्यक् गायकः गायिका वा गायति, अत्यन्तं मधुरः आलापः कृतः, रागाणाम् आरोहण अवरोहणादिकं तत्र मनोधर्म विलासः अपि दृष्टः, तस्य कलाविदः सर्वम् अनुभूतम्, अत्यन्तं सन्तोषः तस्मिन् सन्दर्भे। कालान्तरे यदा सभा अन्य सभां गच्छामः, अन्यस्य गानम् अन्यस्याः वा गानं शृणुमः, तद्वत् आसीत् इदं, तद्वत् नास्ति इदम् इति पूर्वतन सुखानुभव संस्कारः यः अस्ति अधुनातनम् अनुभवं तत्र तस्य विनाशनं करोति। अतः संस्कार पुनः पुनः तादृश
बहूनाम् इदानीमपि तादृशभावः भवति। अत्यन्तं रमणीयमासीत्, बहु शोभनमासीत् जीवनम्, अधुना सर्वत्र क्लेशः एव इति। अतः प्राचीनाः सुखानुभवाः, प्राचीनसुखानुभवसंस्काराः अधुना बुद्धिमारुह्य तत्र यथा, तर्हि सुखानुभवकालः यः अस्ति तत्रापि तत्र दुःखस्य बीजं तेनैव उक्तम् इति अस्माभिः ज्ञातुं शक्यते। अतः यः यः सुखानुभवः इति विभाव्यते सः सर्वोऽपि तत्र दुःखबीजः इति अनेन सूत्रेण। अतः जीवने सुखं सुखानन्तरं दुःखम् इति न, दुःखं दुःखस्य बीजम् इति वक्तव्यम् इति तया धारणया यदि जागरूकतया जीवनानुभवः अस्माभिः तत्र विवेच्यते तर्हि यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते इति तादृश दुःख गौरव बाधितत्वं न स्यात् इति। अतः दुःख विवेचनं यदि सम्यक् क्रियते अनेन विधानेन तर्हि दुःखानां सम्मुखीकरणे यत्किञ्चित् धैर्यम् आयाति। अतः एतत्तु नेगेटिव् इति न, सर्वमपि दुःखमयमेव इति। तर्हि जीवने सर्वं किं तत्र नकारात्मकं चिन्तनं, नेगेटिव् थिङ्किङ्ग् इति अस्य भावनं न करणीयं। सर्वत्रापि कथं तत्र दुःखसम्भावना अस्ति इति जागरूकतया भवितव्यम् इति तं विचारं मनसि आदधाति एतद् विवेचनं। तेन कश्चित् अत्यन्तं दुःखव्यथितः इत्येतं न भवति, यतोहि तस्य बोधः भवति। अतः विवेकिनाम् अयं मार्गः गुणवृत्तिविरोधाच्च इत्यपि दुःखस्य कारणम् उक्तं। गुणवृत्तयः नाम सत्वं रजश्चाभिभूय, नाम सत्वं तमस्सत्वं रजश्चैव रजस्सत्वं तमस्तथा इत्येवं परस्परं गुणानां तत्र निरन्तरं तत्र कस्य प्राधान्यं कस्य गौरवत्वम् इति गुणानां मध्ये परिणाम नैरन्तर्यं भवति, गुणानां परस्परविरोधः भवत्येव। अत एव वयं पश्यामः अर्जुनः तावत्पर्यन्तं युद्धं करिष्यामि इति आगतः, अन्ते तस्य गुणपरिवर्तनं जातं, तत्र शोकमोहग्रस्तत्वं तस्य आगतं, तत्र रजोगुण तमोगुण प्रभावेन। तावत्पर्यन्तं स्वधर्मं करोमि इति धर्मबुद्धि तादृशः आसीत्, अन्ततः तस्य राजसिक तामसिक गुणानां विपर्यय कारणात् तस्य स्वभावाय कदाचित् अस्माकं सौभाग्याय जातं, येन भगवद्गीता अस्माकं लब्धा गुणवृत्तिविरोधेन, परन्तु तस्य दृष्ट्या विषादयोगः एव खलु। तस्मात् गुणानां कदा कथं परिवर्तनं स्यात् इति निरीक्षणम् अस्माभिः कर्तुं न शक्यते, यतोहि तादृशः भवति गुणानां व्यवहारः। यावत्पर्यन्तं जीवनम् अत्यन्तं तत्र योगनिष्ठं न स्यात् तावत्पर्यन्तं गुणानाम् उपरि निग्रहः तु न भवति। अतः कदा कथं गुणानां विपर्ययः जायेत, तत्र गुणप्रधानता जायेत इति वयं वक्तुं न शक्नुमः। अतः सा काचित् निरीक्षिता अनएक्सपेक्टेडनेस्, अतः सर्वदा आतङ्कः, सर्वदापि तत्र दुःखसम्भावना इत्येवं जीवनस्य सर्वविध अनुभवेषु दुःखस्य सम्भावना अस्ति। अतः विवेकिनः सर्वमपि हेयं, सर्वं सत्वरजस्तमो गुणमयं प्रकृति संबद्धं सर्वमपि दुःखमेव भवति इति हेयस्य विमर्शः अनेन प्रकारेण चतुर्षु व्यूहेषु अयं प्रथमः अंशः हेयम् इति। अतः एवं हेयस्य विषये विवेचनं करणीयमस्ति। तर्हि प्रश्नः भवति, अस्य एतादृशस्य दुःखस्य किं कारणम्? अस्य हेयस्य एतादृशं दुःखं यदस्ति नानारूपम् आध्यात्मिकादिभेदेन विद्यमानं दुःखं वा स्यात्, अथवा एवं परिणामतापसंस्कारादिरूप दुःखं वा स्यात्, इत्येवं नाना मुखयुक्तम् इदं दुःखं कथं प्राप्नोत्यस्मात् इति अवश्यं तस्य विवेचनं करणीयं। यदि समूलम् अस्य दुःखस्य निवारणं करणीयं तर्हि दुःखस्य कारणं हेय हेतुः, यत् हातुं योग्यं तस्य किं कारणं, यत् त्यक्तव्यमस्ति, यत् निवारणीयमस्ति, यत् दुःखमस्ति तस्य किं कारणम् इत्यस्य विवेचनं करणीयं, विवेचनं कृतमस्ति आचार्यैः, पूर्वाचार्यैः, पतञ्जलि महर्षिभिः। दृश्यसंयोगः हेयहेतुः इति सूत्रं, तत्र पातञ्जलमिदं सूत्रं, तत्र द्रष्टुः दृश्यस्य च संयोगः एव हेयस्य हेतुः
तस्य हेतुः अविद्या पुनः एवं चेत् अत्र पदार्थद्वयं ज्ञातव्यमस्ति द्रष्टा दृश्यम् अन्योपि एकः पदार्थः संयोगः अन्यदपि यत्किञ्चित् तत्त्वं संयोगः इति तत्र द्वैतसिद्धान्तः अस्ति योग शास्त्रे योगशास्त्रमपि द्वैतशास्त्रम् इति विभाव्यते तत्रापि तत्त्वद्वयं द्रष्टा दृश्यम् इति प्रकृतिः पुरुषः इति अनयोः प्रकृतिपुरुषयोः संयोगः द्रष्टुः दृश्यस्य च संयोगः एव दुःखस्य कारणं द्रष्टा तर्हि कः इति प्रश्ने सति द्रष्टा दृशिमात्रः शुद्धः अपि प्रत्ययानुपश्यः इति द्रष्टा नाम चैतन्यं दृशिमात्रः शुद्ध चैतन्यरूपः तस्मिन् यत्किञ्चित् परिवर्तनं नायाति तत्र दृश्यं यदस्ति प्रकृतिः या अस्ति तत्र नानाविध धर्म लक्षण अवस्था परिणामाः भवन्ति चित्ते अपि तत्र निरोध परिणामः समाधि परिणामः एकाग्रता परिणामः इत्येवं नानाविध परिणामाः तत्र प्रकृत्यंशे दृश्यांशे नानाविध परिणामाः भवन्ति सर्वात्मना अप्रतिसंक्रमः शुद्धः शुद्धत्वं नाम संक्रांतत्वं नाम यस्य प्रतिसंक्रमः अथवा अवस्थान्तरं नास्ति शुद्ध चैतन्य रूपमेव सर्वदा सर्वात्मना भवति सः द्रष्टा परन्तु सः दृश्ये प्रतिबिम्बितः भवति प्रत्ययानुपश्यः इत्येतत् भाष्यानुसारं तत्र दृश्ये तत्र बुद्धौ प्रतिबिम्बितत्वं चैतन्यस्य सा प्रत्ययानुपश्यः इति एवं सः द्रष्टा दृश्यं नाम किम् इति चेत् प्रकृतिः सामान्यतः उक्तं पूर्वं सौत्रमिदं वचनमस्ति प्रकाशक्रिया स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् इत्यस्य तस्य निर्वचनं भवति अवगन्तव्ये सति तत्र भूत इन्द्रियात्मकं भूतानि पञ्चमहाभूतानि यानि सन्ति अनन्तरम् इन्द्रियाणि यानि सन्ति दशेन्द्रियाणि तद्रूपेण प्रतीयमानं यदस्ति पुनः तस्यापि तत्र समग्र सांख्य व्यवस्था तत्र अलिंगं तत्र लिंगमात्रम् अनन्तरं तत्र अहंकारः अनन्तरं तत्र सूक्ष्म भूतानि तदनन्तरं स्थूल भूतानि इन्द्रियाणि इत्येवं या समग्र व्यवस्था सा भूतेन्द्रियात्मक शब्देन तत्र तत्र इंगिता वर्तते सूचिता वर्तते अतः भूतेन्द्रियात्मकम् इति वयं यदा वदामः तत्र अत्यन्त मूल प्रकृतेः आरभ्य प्रतीयमान इंद्रियगोचरतया विद्यमानः यः अयं पञ्चभूतात्मकः प्रपञ्चः अत्रत्य यद्यद् भौतिकं तत्त्वं सर्वमपि तत्र भूतेन्द्रियात्मकम् इति पदेन ग्राह्यं तत्रापि तस्य स्वभावः अपि प्रकाशक्रियास्थितिशीलता इति तस्य उक्तं प्रकाशः सत्त्वं क्रिया रजः स्थितिः नाम तत्र तमः इत्येवं इदं विपरिवर्तमानं भवति इति प्रकाशक्रिया स्थितिशीलतया सर्वदापि तस्य कदाचित् प्रकाशः कदाचित् क्रिया कदाचित् स्थितिः इत्येवं यथा गुणवृत्तिविरोधः इति पूर्वत्र उल्लिखितं स च गुणवृत्तिविरोधः कस्मिन् अंशे इति चेत् दृश्यांशे एव इति अनेन निर्वचनेन तस्य सम्बन्धः द्रष्टव्यः द्रष्टरि न कोऽपि तत्र परिणामः प्रकाशरूपेण वा क्रियारूपेण वा स्थितिरूपेण वा तादृशः परिणामः प्रतिसंक्रमः नास्ति परन्तु दृश्ये एव भवति अनन्तरं अस्य दृश्यस्य प्रयोजनद्वयम् एकं तावत् भोगः अपरं प्रयोजनं भवति अपवर्गः इति अपवर्गो नाम मोक्षः अस्यैव दृश्यस्य नाम अत्र भूतेन्द्रियात्मकस्य गुणत्रयात्मकस्य अस्य दृश्यस्य उभयविधः उपयोगः भवितुम् अर्हति एकः तावत् यथा बहुभिः जीवनं क्रियते अविवेकिभिः तत्रैव भवति लौकिक अनुभवे एव सः भोगः अपवर्गो न इदं सर्वं तत्र प्रकृत्यात्मकम् अहं शुद्धः द्रष्टा तत्स्थानं मया प्राप्तव्यं तत्तावत् प्रकृतेः उपयोगेनैव क्रमशः गन्तुं शक्यते स्थूल प्रकृतेः आरभ्य सूक्ष्म रूपेण तत्र मन्दं तदुद्दिश्य गमनं तदेव नानाविध समाधिषु वयं पश्यामः संप्रज्ञात असंप्रज्ञात समाधि सोपानानि यानि सन्ति स्थूलतः अस्मान् सूक्ष्म स्थितिं प्रति नयन्ति वितर्क विचार आनंद अस्मिता रूपानुगमात् संप्रज्ञातः इत्यादि रूपेण तत्र चतुर्विधाः समाधयः तदनन्तरं ऋतंभरा प्रज्ञया
अन्ततः नानाविध संस्काराणाम् उपशमः अनन्तरं कैवल्यम् इति। अतः इदमेव दृश्यं साधनं भोगार्थं वा अपवर्गार्थं वा। अतः द्रष्टृरूपेण झटिति संकल्पमात्रेण द्रष्टृरूपेण अवस्थातुं न शक्यते। दृश्यस्य उपयोगेनैव द्रष्टृरूपेण अवस्थानमपि शक्यते। नानाविध योग अवयवानां कुत्र अनुष्ठानम् इति चेत् प्रकृत्यंशे एव अनुष्ठानं। यतोहि अनुष्ठातुं द्रष्टरि किञ्चित् नास्ति, अवस्थातुम् अस्ति, अनुष्ठातुं नास्ति द्रष्टरि। अतः अनुष्ठानं प्रकृत्यंशे, अवस्थानं पुरुषरूपेण इत्येवं तत्र द्रष्टा अयम् इदं दृश्यं। संयोगः भवति, स च संयोगः अविद्याकारणतः भवति। सा च अविद्या अनादिरूपा अनादिकालात् प्रवृत्ता इति योगशास्त्रस्य सिद्धान्तः। अनाद्यविद्यातः किं भवति, प्रकृतिपुरुषयोः सम्बन्धः, द्रष्टृदृश्ययोः संयोगः भवति। योऽयं शुद्धः द्रष्टा तत्र दृश्ये प्रतिबिम्बितः भूत्वा दृश्यस्य ये अनुभवाः, यानि यानि परिवर्तनानि, ये परिणामाः प्रकाशक्रिया स्थितिशीलतया स्थूलसूक्ष्म अनुभवद्वारा ये तत्र भेदाः अनुभवाः तत्सर्वं स्वात्मनि भावयति। अतः शुद्धः चेदपि अप्रतिसंक्रमः चेदपि चैतन्यमात्रः चेदपि अनेन संयोगेनैव पूर्वोक्तं हेयं यद्दुःखं तत्प्रति इति अयम् अत्यन्तं प्रधानः विचारः, मूलभूतः सिद्धान्तः योगशास्त्रस्य योगदर्शनस्य। तर्हि किं स्थानं प्राप्तव्यम् इति चेत् तत्र तद्भावात् संयोगभावो हानं तद्दृष्टेः कैवल्यम् इति सूत्रम्। तर्हि किं करणीयम्, अविद्यायाः निवृत्तिः करणीया, अविद्यायाः निवारणं करणीयं। तेन द्रष्टृदृश्य संयोगः तत्र विनष्टो भवति। तदनन्तरं दृशेः कैवल्यम्। दृशिः तन्नाम पुरुषः, तन्नाम चैतन्यं शुद्धरूपेण केवलः पुरुषः प्रकृतिसम्बन्धेन विना अवतिष्ठते। तदा द्रष्टुस्वरूपे अवस्थानम् इति उच्यते आरम्भे। अन्ते च पुरुषार्थशून्यानां गुणानां स्वरूपप्रतिष्ठा वा चितिशक्तिः इति। अतः स्वरूपप्रतिष्ठा, स्वरूपेण अवस्थानं, केवलं पुरुषरूपप्रतिसम्बन्धेन सा स्थितिः प्राप्तव्या। तदेव ज्ञानम्। अत्रैव अस्यैव कैवल्यस्य नाना प्रकारेण पुनः शास्त्रे उल्लेखः क्रियते। सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यम् इति सूत्रान्तरं वर्तते। तन्नाम यत् कैवल्यं शुद्ध एकः एव पुरुषः केवलः यदा भवेत् तदर्थं कः उपायः इति चेत् सत्त्वस्यापि बुद्धेः अपि तादृशशुद्धिसाम्यापादनं सः उपायः। तद्दिशि गमनम्। अनन्तरं पुरुषार्थ अन्ततः तावत् शुद्धिं सत्वं प्राप्नोति, तन्नाम बुद्धि प्राप्नोति, तथापि तत्र परिणाम परिवर्तनशीलता भवति, तेन दुःखं स्यात्। अतः समग्रतया तस्य सत्वस्य सकारणस्य चित्तस्य अंतःकरणस्य बुद्धेः सकारण तादृश्याः बुद्धेः प्रतिप्रसवो भवेत्। नाम स्वकारणे लयः, सकारणस्य स्वकारणे लयः यदा भवति तदा तदपि कैवल्यम् इत्येवं कैवल्यस्य त्रीणि यच्च हानमिति उच्यते त्रीणि निर्वचनानि पुरुषार्थशून्यानां गुणानां परस्परं सम्बद्धान्येव तत्र सोपानक्रमेण अस्माभिः द्रष्टव्यानि। एवं तत् कैवल्यम् इति उच्यते। तत्र अविद्यायाः निवृत्तिः, अविद्यानिवृत्तेः संयोगाभावः, तेन पुरुषः केवलः शुद्धः तिष्ठति। तदर्थं शुद्धिसाम्यम् आपादनीयम्। अन्ते च सत्त्वस्य प्रतिप्रसवार्थं या धर्ममेघ समाधि स्थितिः प्राप्तव्यं, तेन कैवल्यं सिद्ध्यति इति हान स्वरूपस्य अत्यन्तं स्पष्टता तत्र अस्माभिः योगसूत्रे दृश्यते। इदानीम् अन्तिमः तत्र अंशः अस्ति हानोपायः इति। अस्यैव विषये इदानीं योगदीपे सर्वत्र चर्चा भवति। हानोपायस्य विषये एव बहुधा चिन्तनं। हेयहेतुः हानम् इत्येतत् त्रयस्य विषये बहुधा चर्चा न दृश्यते। हानोपायस्य अत्यन्तं स्थूलोपायस्य, हानोपायान्तर्गतस्य स्थूलतमस्य अवयवस्य, तन्नाम
आसन प्राणायामस्य विषये एव बहुधा चर्चा विश्वयोगदिने भवति, परन्तु टिप् ऑफ द आइसबर्ग इति आङ्ग्लभाषायां यत् उच्यते तत् अस्ति तथा हानोपायान्तर्गत स्थूलतमः अंशः अस्ति आसनं प्राणायामः इति। अवशिष्टः समग्रः तत्र विषयः तत्र चतुर्व्यूह व्यवस्था परिचयेनैव ज्ञायते, अन्यथा तदेव सर्वमिति मन्वानाः तत्रैव बहुधा जनाः रमन्ते। कस्याः व्यवस्थायाः इदं शिखररूपेण दृश्यते, नाम दूरात् दृश्यमाने पर्वतस्य शिखरमेव दृश्यते, तत्र आसनप्राणायामादिकम् एवमेव शिखरतया तद् दृश्यते अधुना, परन्तु समग्रः महान् विशालः पर्वतः अथः यथा भवति, यथा यथा निकटं गच्छामः तदा पर्वतस्य वैशाल्यम् अस्माभिः अनुभूयते। एवमेव यदा चतुर्व्यूह व्यवस्थया सम्यक् शास्त्रस्य परिचयं प्राप्नुमः, ओ तर्हि तद् कश्चित् अंशः उपरिप्लवः उपरितमः अंशः एव अस्माभिः दृष्टः, अत्यन्तं विशालं विशिष्टं व्यवस्थितं सम्यक् विद्यमानमिदं शास्त्रं वर्तते इति अस्माभिः तत्र परिचयः तत्र नैकट्यम् अस्य शास्त्रस्य चतुर्व्यूह व्यवस्थया प्राप्तव्यं। तर्हि हानोपायः हानस्थितिः तन्नाम कैवल्यं, तत् प्राप्त्यर्थं किं करणीयं? विवेकख्यातिः प्राप्तव्या, अविप्लवा विवेकख्यातिः एव हानोपायः। तत्र मोक्षार्थं कः उपायः, कैवल्यार्थं कः उपायः चेत् विवेकख्यातिः। विवेकख्यातिः नाम विवेकख्यातिः स्पष्टः अवबोधः, विवेकरूपः स्पष्टः। विवेको नाम कः? इयं प्रकृतिः, इदं दृश्यम्, अहं तु द्रष्टा शुद्धः चैतन्यस्वरूपः इति यः विवेकः, बहुधा अस्य विवेकस्य विषये तत्र स्पष्टता भवति जीवने, नाम तत्र ग्रान्थिकम् अवगमनं भवति चेदपि तात्विकं बोधात्मकम् अवगमनं न भवति। अतः केवलम् ओ अहं पुरुषः इदं दृश्यम् इति केवलया विवेकख्यात्या नालम् अविप्लवा विवेकख्यातिः इति उक्तं। यस्य तत्र अविचला नाम विचालयितुम् अशक्यतया तत्र दृढा काचित् विवेकख्यातिः प्राप्तव्या, तेन अविद्यानिवृत्तिः, अविद्यानिवृत्त्या संयोगनिवृत्तिः, प्रकृतिपुरुषसंयोगनिवृत्तिः, अनन्तरं कैवल्यम् इति व्यवस्था। परन्तु सा विवेकख्यातिः तु कथं प्राप्यते? अविप्लवापि सा करणीया। विवेकख्यातिः अधुनैव अस्माभिः प्राप्ता, तन्नाम प्रकृतिः भिन्ना, पुरुषः भिन्नः, अस्माभिः पुरुषरूपेण अवस्थातव्यम् इति तु विवेकज्ञानं तु प्राप्तं, परन्तु दृढ अविप्लवज्ञानरूपेण तत् कथं परिवर्तयितुं शक्यते इति चेत् तत्रैव योगाङ्गानाम् उल्लेखः भवति। तत्रापि तत्र स्तरत्रैविध्यं तत्र योगसूत्रे विद्यमानसाधनानि यानि सन्ति, तत्र उपायाः ये सन्ति, तत्रापि स्तरत्रैविध्यम् अस्माभिः उपलक्ष्यते। समाहितचित्तस्य उत्तमाधिकारिणः विवेकख्यात्यर्थम् उपायाः इति, पुनः व्युत्थितचित्तस्य, व्युत्थित नाम विचलितचित्तस्य अन्ये केचन उपायाः उक्ताः विवेकख्यात्यर्थं, बहुव्युत्थितचित्तस्य अत्यन्तमेव विचलितचित्तस्य अत्यन्तमेव संसारे विलग्नचित्मानसस्य उपायाः इत्येवं स्तरत्रये। अभ्यासवैराग्ये समाहितचित्तस्य अत्यन्तं संस्कारवतः पूर्वाभ्यासयुक्तस्य, यथा पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः इति गीतायां यदुक्तं, पूर्वाभ्याससंस्कारवच्चित्तं समाहितचित्तं तद्वान् यः सः उत्तमाधिकारी, तस्य अभ्यासवैराग्ये एव पर्याप्ते। परन्तु यः व्युत्थितचित्तः किञ्चित् कदाचित् तस्य मनः शाम्यति, बहुधा तत्र विचलितता अपि अस्ति, बहिर्मुखता अस्ति, तस्य क्रियायोगः इति व्यवस्था। एतत् सर्वं भाष्यगत व्यवस्थापनं, भाष्ये एव अस्य सर्वस्यापि उल्लेखः वर्तते। तत्र तपस्वाध्यायेश्वर प्रणिधानरूप सोपानत्रयात्मक क्रियायोगः तत्र व्युत्थितचित्तस्य, अत्यन्तं व्युत्थितचित्तस्यैव यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधि रूपः अष्टाङ्गयोगः इति। एवं तत्र व्यवस्था, हानोपायस्यापि एवं व्यवस्था। एवं एषः अत्यन्तं संक्षिप्तः परिचयः। इतोपि एतद्विषये एकैकस्यापि विषये विस्तरेण चर्चयितुं शक्यते, परन्तु एतं संक्षेपं तत्र परिचयं कारितवान् हठयोग भगवत्कृपया आचार्याणाम् अनुग्रहेण। एवं चतुर्धा येषाम् उपायानाम् एषः सारसङ्ग्रहः। संक्षेपतः वक्तव्यं चेत् सर्वोऽपि ग्रन्थः अत्र सङ्गृहीतः,
तत्र समाधिपादः, साधनपादः, विभूतिपादः, कैवल्यपादः इति चतुर्षु पादेषु 2500 सूत्राणि यानि सन्ति तस्य सर्वस्यापि संग्रहः तत्र समाधिपादस्य विषयाः तावत् तत्र हानोपाय अंगत्वेन आयान्ति। अनन्तरं पादस्य अंशाः अपि तत्र वैशिष्ट्य विभूतिपादस्य अंशाः तावत् तत्र तत्र समाधेः फलरूपेण विद्यमानाः ते सन्ति। अनन्तरं तदपि हानोपायाङ्गतया एव भवति। अनन्तरं कैवल्यपादस्य विषयाः हेयहेतु हानोपाय अंशाः तत्र तत्र अस्माभिः तस्य विवरणं द्रष्टुं शक्यते। एवं यः कोऽपि अंशः न त्यक्तः साररूपेण सर्वस्यापि अत्रैव सङ्कलनं समग्रः ग्रन्थः अत्र चतुर्षु उपायेषु योजयितुं शक्यः, येन सर्वमपि शास्त्रं किमर्थमस्ति इति चेत् मननार्थं। तर्हि समग्रस्य योगशास्त्रस्य मननं निदिध्यासनादिकं करणीयं चेत् अनेन शास्त्रीयविधानेन यदि तस्य ग्रहणं क्रियते तर्हि मननसौकर्यम् अनेन भवति। नाम इयं युक्तिः नाम केवलं योगसूत्राय इति न, इतरेषां शास्त्राणां कृते अपि इयमेव युक्तिः उपयोक्तुं शक्या। एकस्मिन्नपि यस्येह शास्त्रे लब्धास्पदा मतिः तशास्त्रम् अन्यदपि आशु युक्तिज्ञत्वात् प्रबुध्यते इति वचनमस्ति। तन्त्रयुक्तीनां विषये इदं वचनम् उच्यते। युक्तिः यदि गृहीता यस्य कस्यापि शास्त्रस्य हृदयं यदि गृहीतं मूलभूता युक्तिः गृहीता तन्नाम चतुर्व्यूहात्मिका या योगसूत्रीया युक्तिः एतामेव युक्तिम् इतरशास्त्रेषु अपि वयं तस्य अतिदेशं कृत्वा वयं ग्रहीतुं शक्नुमः। सर्वशास्त्रग्रहणार्थमपि अयम् उपायः। योगशास्त्रस्य सारः यथा अस्माभिः गृहीतः, हृदयं यथा गृहीतं चतुर्व्यूहव्यवस्थया, इतरशास्त्रतात्पर्य अवलोकनार्थमपि इयं युक्तिः इति नाम सा च युक्तिः बहुधा प्रयुक्तापि अस्ति। नाम इतरशास्त्रैः अपि अन्यशास्त्रैः अपि नाम चिकित्साशास्त्रे बौद्धदर्शने अपि एवं दृश्यते। अन्यत् अत्यन्तं विशिष्टः अंशः इति चेत् दैनन्दिनजीवने अपि अस्य उपयोगः कर्तुं शक्यते। कश्चित् दुःखितः भवति तस्य वयं साहाय्यं कर्तुम् इच्छामः, चतुर्व्यूहव्यवस्थां स्मरामः। भवान् पीडितः, भवती पीडिता अस्ति, दुःखित कौन्सिलिङ्ग् इति उच्यते। येषु दिनेषु सैकलाजिकल् कौन्सिलिङ्ग् स्ट्रेस् इत्यादि उच्यते। तर्हि तस्य स्ट्रेस् इत्येतत् दुःखं, स्ट्रेस् तत्र हेतुः कः, अनन्तरं तत्र स्ट्रेस् रिलीफ् भूत्वा भवता किं करणीयमस्ति, तस्य के उपायाः इत्येवं जीवने तत्र पर्वतायमानाः तत्र समस्याः भवन्ति। दुःखं तथा अस्ति, गुरुदुःखं प्राप्तमस्ति मया इति विभाव्यते, परन्तु चतुर्व्यूहैः चतुर्धा तस्य दुःखस्य भेदनमपि कर्तुं शक्यते यदि एतं युक्तिक्रमं वयं तत्र तत्सन्दर्भे दुःखसन्दर्भे एवं चतुर्धा यदि विमर्शः अस्माभिः क्रियते चेत् समस्यायाः परिहारः भवति इति। तर्हि सेल्फ कौन्सिलिङ्ग् अपि भवति, इतरेषां सौकर्यं यदि सम्पादनीयं, दुःखनिवारणार्थं किञ्चित् सहयोगः दातव्यः, एतत् सोपानचतुष्टयम् अस्माभिः तत्र उपयोक्तुं शक्यते। अतः अत्यन्तं मननीयः एषः चतुर्व्यूहक्रमः। एतद्विषये एतावदुक्त्वा विरमामि। अवसरं प्रदत्तवद्भ्यः ज्येष्ठेभ्यः पूर्णप्रज्ञशोध संस्थान वरिष्ठेभ्यः अत्रत्येभ्यः मदीयाः प्रणामाः। एतावत् कालपर्यन्तं विद्वत् तल्लजेन जयरामन् महोदयेन सुष्ठु व्याख्या व्यधायि। यद्यपि बहवः शास्त्रम् अधीयानाः दृश्यन्ते, परन्तु शास्त्रस्य हार्दं सम्यक् नावगच्छन्ति। अस्य तु अस्थिगतमस्ति योगशास्त्रं। सम्यगयं प्रत्यपीपदत् योगशास्त्रप्रमेयानिति महतः प्रमोदस्य विषयः। आदौ आधिव्याधिनिवारणाय योगः अस्माभिः अनुसन्धेयः इति प्रत्यपीपदत्। दुःखनिवृत्त्यर्थं योगः उपादेयः। अत्रापि चतुर्व्यूहव्यवस्था विद्यते। न केवलं योगशास्त्रे चतुर्व्यूहव्यवस्था चत्वारि सोपानानि भवन्ति, अपि तु वैद्यके बौद्धसमयेपि चत्वारि सोपानानि सन्ति, चतुर्व्यूहव्यवस्था विद्यते इति सम्यगेव
निरूपयामास अयं जनः निरूपयदयं जनः दुःखं हेयं तत्रापि हेयं दुःखम् अनागतम् इति सूत्रं स्वीकृत्य तस्य व्याख्या कृता। यद्यपि अनागतम् इति पदस्य कृत्यं न प्रतीमः वयम् अध्ययनावसरे, गतं तु अनुभूतं दुःखम् अनुभूतमेव, तत्र किमपि कर्तुं न शक्यते, कोऽपि विचारः न प्रसरति तस्मिन् विषये। एवमेव वर्तमान दुःख विषयेपि अनुभोक्तव्यम् अवश्यं, कृतं पूर्वकृतं कर्म इतिवत् अनुभोक्तव्यमेव। तत्रापि निवारणार्थं कश्चन प्रयासो विधीयते, क्वचित् भवति क्वचित् न भवति। परन्तु अनागतं यद् दुःखमस्ति, एष्यमाणं यदस्ति तस्य कारणं किम्? इदानीं लैफ् स्टैल् अस्ति अस्माकं। प्रातः आरभ्य रात्रिपर्यन्तम् उपविश्य कर्म कुर्मः। देहे कुत्रापि कदापि अस्माकं श्रमः न स्वीक्रियते। तस्मात् नानाविधानि रोगाणि अत्र आगतानि अस्माकम्। एतेषां रोगाणां निदानं किमिति विचार्य रोगनिवारणोपायः अस्माभिः आश्रयितुं शक्यते। तद् अस्माभिः अवगन्तव्यमिति अनागतपदेन तस्य अस्माकं सङ्ग्रहः कर्तव्यः। कथं रोगस्य निवारण उपायः कर्तव्यः, रोगनिदानानि कारणानि कानि भवन्ति इत्यादिविषये अस्माभिः अवधानं देयमिति सम्यगेव एतं विषयं वयं निरूपयामास। दुःखस्य कारणं, भयस्य च कारणं प्रकृतिसम्बन्ध एव। प्रकृतिसम्बन्धाद् दुःखं भवति। सत्वरजस्तमांसि अस्मान् सर्वदा दुःखं प्रापयन्ति। अस्य तु निवारणार्थम् अस्माभिः विषयेन्द्रियसम्प्रयोगः परित्याज्यः। तदर्थम् अविद्यानिवृत्त्यर्थं प्रयासः कर्तव्यः। अविद्यानिवृत्तिश्च चैतन्यस्य विज्ञानेनैव भवितुमर्हति इति प्रकृतिपुरुष विवेकोपायाः सर्वे अस्माभिः अनुसन्धेयाः इति तत्तद्दर्शनमर्यादाम् अवलम्ब्य अनेन विदुषा सर्वे विषयाः संक्षेपेण सम्यक् निरूपिताः विद्यन्ते। तस्य व्याख्यानश्रवणेन अस्माकं महान् आनन्दः जातः। तस्य व्याख्यानस्य सारं वयं कृतवन्तः। विस्तरेण च अस्य व्याख्यानस्य लेखनं भवतु। सर्वे विद्वांसः समग्रेपि भारतदेशे अस्य अवगमेन, अस्य अध्ययनेन परितुष्टाः भवन्ति, ज्ञानिनः भवन्ति इति आशास्महे। एतदर्थम् अहम् आम्रण्यं प्रकाशयामि, अधमरणोऽस्मि। वयं सर्वे अत्यन्तम् आनन्दतुन्दिलाः। भवतु श्रेयः भगवतः कृपया, भगवतः कृष्णस्य कृपया जयरामन महोदयस्य इति एतावदुक्त्वा उपरमामि विस्तरात्। ये चात्र श्रुतवन्तः विद्वत्तल्लजाः तथा इतः परम् अन्तर्जालमाध्यमेन अन्ये शृण्वन्ति च, तेषां सर्वेषामपि भगवतः कृपया ज्ञानम् अभिवर्धताम् इति आशास्य उपरमामि विस्तरात्। श्रीकृष्णः प्रीयताम्। गृहीतोऽस्मि आचार्य, प्रणाम। महान् सन्तोषः। पुनः पुनर्मिलामः। धन्यवादः। धन्यवादः।